काचिद्गायति किन्नरी कलपदं वाद्यं दधानोर्वशी रम्भा नृत्यति केलिमञ्जुलपदं मातः पुरस्तात्तव कृत्यं प्रोज्झ्य सुरस्त्रियो मधुमदौ व्याघूर्णमाने क्षणं नित्यानन्दसुधाम्बुधिं तव मुखं पश्यन्ति हृष्यन्ति च ताम्बूलोद्भासि वक्त्रैः त्वदमलवदनालोकनोल्लासि नेत्रैः चक्रस्थैः शक्तिसङ्घैः परिहृतविषया सङ्गमाकर्ण्यमानम् गीतज्ञाभिः प्रकामं मधुरसमधुरं वादितं किन्नरीभिः वीणाझङ्कारनादं कलय परशिवानन्दसन्धानहेतोः अर्चाविधौ ज्ञानलवोऽपि दूरे दूरे तदा पादकवस्तु जातं प्रदक्षिणीकृत्य ततोऽर्चनन्ते पञ्चोपचारात्मकमर्पयामि यथेप्सितमनोगतप्रकटितोपचारार्चितां निजावरणदेवता गणवृतां सुरेशस्थितां कृताञ्जलिपुटो मुहुः कलितभूमिरष्टाङ्गकैः नमामि भगवत्यहं त्रिपुरसुन्दरित्राहि माम् विज्ञप्तिरवधेहि मे सुमहता यत्नेन ते सन्निधिं प्राप्तं मामिह कान्दिशीकमधुना मातर्न दूरीकुरु चित्तं त्वत्पदभावने व्यभिचरेत् दृग्वाक्च मे जातु चेत् तत्सौम्ये स्वगुणैर्बधान न यथा भूयो विनिर्गच्छति क्वाहं मन्दमतिः क्व चेदमखिलैः एकान्तभक्तैः स्तुतं ध्यातं देवि तथापि ते स्वमनसा श्रीपादुकापूजनम् कादाचित् कमदीयचिन्तनविधौ सन्तुष्टया शर्मदं स्तोत्रं देवतया तया प्रकटितं मन्ये मदीयानने नित्यार्चनमिदं चित्ते भाव्यमानं सदा मया निबद्धं विविधैः पद्यैः अनुगृह्णातु सुन्दरी इति श्रीपरमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ त्रिपुरसुन्दरीमानसपूजास्तोत्रं सम्पूर्णम्।